वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। अहं प्रोफेसर किशोरचंद्र पाढ़ी। अधुना लघुशब्देन्दु शेखरस्य संज्ञा प्रकरणस्य रप्रत्याहारः इति विषयम् आधृत्य विचारम् उपस्थापयामि। अस्य पाठ्यांशस्य नाम भवति रप्रत्याहारः। पाठ्यस्य मुख्यांशाः भवन्ति रप्रत्याहारः, रप्रत्याहार स्वीकारे प्रमाणं, रप्रत्याहारस्य प्रयोजनं, रप्रत्याहार खंडनं, रप्रत्याहार खंडने पाणिनिमतं, भाष्यकारस्य मतं, हसादि प्रत्याहारे टग्रहणापत्तिरिति शंका, अस्याः शंकायाः समाधानम् एवं च अन्तिमे तवल्लकारः इति रूपसिद्धि प्रकारः। एवं क्रमेण तत्र विषयाः उपस्थाप्यन्ते। आदौ उपक्रमः विविच्यते। पाणिनि व्याकरणस्य मूलं माहेश्वरसूत्राणाम् अनुबन्धः। लाघवम् अस्य व्याकरणस्य वैशिष्ट्यम् अस्ति। तच्च लाघवम् अणादि प्रत्याहार द्वारा सिद्ध्यति। अणादि संज्ञाः अनुबन्धाधीनाः भवन्ति। अणादि संज्ञाः आदिरन्तेन सहेता इति सूत्र सहकारेण अयोन इत्यादि सूत्रैः एताः संज्ञाः निर्मीयन्ते। आदिरन्तेन सहेता इति सूत्रेण याः संज्ञाः विधीयन्ते ताः संज्ञाः पाणिनि व्याकरणे प्रत्याहार शब्देन व्यवह्रियन्ते। तदुक्तं भट्टोजिदीक्षितेन सिद्धान्तकौमुद्यां संज्ञा प्रकरणे आदिरन्तेन इति एतत् सूत्रेण कृताः याः संज्ञाः ताः प्रत्याहार शब्देन व्यवह्रियन्ते इति। प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः यत्र इति व्युत्पत्त्या बाहुलकात् अधिकरणे अर्थे घञ् प्रत्ययो भवति। अत्र प्रत्याहार शब्दः यौगिकः वर्तते। अतएव अस्य शब्दस्य व्युत्पत्ति भवति प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः यत्र इति। अत्र अधिकरणे अर्थे घञ् प्रत्ययः विधीयते। अकर्तरि चकारके संज्ञायाम् इति सूत्रेण घञ् प्रत्ययस्य विधानं भवति। इत्थम् अयं प्रत्याहार शब्दः निष्पन्नः। आदिरन्तेन सहेता इति सूत्रेण विहितासु अनादि संज्ञासु योगरूढ़ः अयं प्रत्याहार शब्दः। यदि योगमात्रं प्रत्याहार शब्दः इति अस्माभिः स्वीकरिष्यते तर्हि दोषः भवति। कुत्र दोषः? न अप्रभृति संज्ञासु प्रत्याहार शब्दस्य प्रयोगः स्यात्, परन्तु अत्र प्रत्याहार शब्द प्रयोगः न इष्टः। यतोहि अकारादयो वर्णाः अणोदित सवर्णस्य च प्रत्ययः इति सूत्रेण अष्टादशानां स्वप्रभेदानां बोधकाः भवन्ति। अतएव अत्र केवलं
जौगरूढ़ अयम शब्द इति स्वीकरणीयः। प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः अस्मिन्निति प्रत्याहारः अणादि अण अच अट अक इत्यादि। अथवा प्रतिकार्यम आह्रियन्ते इति, अथवा प्रत्याह्रियन्ते संक्षिप्यन्ते संकोच्यन्ते इति प्रत्याहाराः अणादि संज्ञाः। एवं प्रकारेण तत्र व्युत्पत्तयः आचार्यैः कृताः दृश्यन्ते। तदर्थानि एतानि सूत्राणि विहितानि। प्रत्याहारश्च लाघवेन शास्त्र प्रवृत्त्यर्थ इति प्रक्रिया कौमुद्याः प्रसाद टीकायां प्रतिपादितम् अस्ति। अस्य प्रत्याहारस्य का उपयोगिता इति विचार प्रसंगे प्रसाद टीकायाम् उक्तं लाघवेन शास्त्र प्रवृत्त्यर्थ। प्रत्याहार शब्दः अष्टाध्याय्यां पाणिनिना न कुत्रापि व्यवहृतः। अस्य प्रत्याहार शब्दस्य प्रयोगः अष्टाध्याय्यां न कुत्रापि उपलभ्यते। परन्तु आदिरन्तेन सहेता इति सूत्रं निर्माय प्रत्याहार निर्माण पद्धतिः पाणिनिना सूचिता। ऋक्तन्त्रे प्रत्याहार शब्दस्य प्रयोगः समुपलभ्यते, तथा प्रत्याहारार्थो वर्ण अनुबंधो व्यंजनम जावतिथः तावतां तदादीनां ततः पराणाम इति ऋक्तन्त्रे लिखितम् अस्ति। मन्ये प्रत्याहार शब्दस्य प्रयोगः आदौ ऋक्तन्त्रे व्यवहृतः। पाणिनि शास्त्र प्रवृत्ति मूलभूताः एकचत्वारिंशत् प्रत्याहाराः इति प्राचीनाः वैयाकरणाः प्रतिपादयन्ति। श्रीरामचन्द्रेण प्रक्रिया कौमुद्याम् अस्मिन् विषये एकः श्लोकः समुदाहृतः। तथा एकस्मात् वन्यणवटौ द्वाभ्यां शस्त्रिभ्यः एव कणमाः स्युः ज्ञेयौ चयौ चतुर्भ्यो रः पंचम्यः शलौ षड्भ्यः इति। अत्र श्लोकान्तान् एकचत्वारिंशत् प्रत्याहारान् निर्दिश्य लकारस्थ अवर्णेन सहचर्यमाणो रेफ रप्रत्याहार इति रप्रत्याहारोऽपि तेन अंगीकृतः। इत्थं द्विचत्वारिंशत् प्रत्याहाराः तैः उररीकृताः। अस्मिन् श्लोके एकचत्वारिंशत् प्रत्याहाराः प्रदर्शिताः। तदनन्तरं रप्रत्याहारोऽपि अंगीकृतः। समिल्य द्विचत्वारिंशत् प्रत्याहाराः तेन अंगीकृताः। किन्तु ये नव्यवैयाकरणाः सन्ति ते तु नियम चर इति एतेषां त्रयाणां प्रत्याहाराणां प्रयोगं दृष्ट्वा चतुश्चत्वारिंशत् प्रत्याहाराः इति स्वीकृतवन्तः। अर्थात प्रत्याहार द्वयम् अधिकतया एभिः अंगीकृतम्। वासुदेव दीक्षितेन उक्तं यत् स्यात् एको वन्यणवटे सेण द्वौ त्रयः कणाभ्यां चत्वारश्च चमाभ्यां पंचयराभ्यां शलाभ्यां षट्। अनेन श्लोकेन त्रिचत्वारिंशत् प्रत्याहाराः
तेन प्रतिपादितः भटोजि दीक्षितेन च लणसूत्रे अकारश्च इति प्रोक्तम तेन लणसूत्रस्थम इत्संज्ञकम अकारम आदाय र प्रत्याहारोपि अंगीकृतः इत्थम चतुश्चत्वारिंशत् प्रत्याहाराः नव्यैः अंगीकृताः। अधुना लणसूत्रस्थः अकारः अनुनासिकः इत्यस्मिन् विषये विचारः करिष्यते। तत्र हयवरट् इति सूत्रात् आरभ्य हल् सूत्र पर्यन्तं 10 सूत्राणि सन्ति। तत्र हय वर इत्यादिषु सर्वेषु वर्णेषु अकारः अस्ति। स च अकारः उच्चारणार्थः, किन्तु लणसूत्रे यः अकारः वर्तते सः इत्संज्ञकः इति भट्टोजि दीक्षितेन प्रतिपादितम्। एवं च सः अकारः अनुनासिकः इति तैः उक्तम्। लणसूत्रस्थः अकारः अनुनासिकः, अतः उपदेशे अजनुनासिक इति सूत्रेण इत्संज्ञा भवति। अन्त्यो वर्णः इत्संज्ञकः, अतः येषाम् अन्त्या इतः इति सिद्धान्तकौमुद्यां दीक्षितेन उक्तम्। परन्तु लणसूत्रस्थस्य लकारस्य अकारः न अन्त्यो वर्णः। अन्त्ये तु लणसूत्रस्य णकारः वर्तते, अकारः नास्ति, तर्हि तस्य अकारस्य इत्संज्ञायाः प्राप्तिरेव नास्ति। तथा च एतद् अर्थं दीक्षितेन सिद्धान्तकौमुद्यां पृथक्तया उक्तं लणसूत्रे अकारश्च, अर्थात् येषामन्त्या इतः इति आदौ उक्तं। येषां सर्वेषां 14 सूत्राणाम् अन्त्ये विद्यमानाः ये वर्णाः ते तु इत्संज्ञकाः, किन्तु लणसूत्रे यः अकारः वर्तते तस्य अकारस्य अनन्त्यत्वात् अपि तस्य अकारस्य उपदेशे अजनुनासिक इति सूत्रेण इत्संज्ञा भवति इति तैः उक्तम्। लणसूत्रस्थस्य अकारस्य इत्संज्ञकत्वे किं फलम् इत्यस्मिन् विषये चर्चा करिष्यते। यदि लणसूत्रस्थः अकारः इत्संज्ञकः इति दीक्षितेन प्रतिपादितः, तर्हि तस्य किं फलम् अस्ति, किं प्रयोजनम् अस्ति इति अस्माकं मनसि शङ्का जागर्ति। अकारस्य इत्संज्ञकत्वे फलं भवति रप्रत्याहारः सिद्धिः। अन्त्येन इता रघटकेन इत्संज्ञकसदृशेन अकारेण सह उचार्यमाणः आदिः अर्थात् रेफः, सः रेफः तयोः रेफस्य अकारस्य च समुदायरूपः र इति आदिवर्णस्य रेफस्य मध्यगवर्णस्य लकारस्य च बोधको भवति। तदुक्तं दीक्षितेन लणसूत्रस्थ अवर्णेन सहचर्यमाणो रेफो रलयोः संज्ञा भवति। अतएव इस संज्ञायाः फलं भवति रप्रत्याहार सिद्धि एवं च रप्रत्याहारे वर्णद्वयस्य बोधः भवति रेफस्य लकारस्य च। एवं च रप्रत्याहारस्य निर्माणं कथं भवति? आदिवर्णः रेफः, अन्त्यवर्णः अकारः, अतएव र इति जातं। तत्र र इति उक्ते र
हयवरट् इत्यत्र र, तदनन्तरं ट, तदनन्तरं ल, तदनन्तरम अ। किन्तु तत्र टकारस्य इत्संज्ञकवर्णत्वात् न ग्रहणम्, अन्त्यस्य कारस्य न ग्रहणम्, अतएव र प्रत्याहारे रलयोः बोधः भवति। तदनन्तरं र प्रत्याहारः यदि भट्टोजी दीक्षितेन अंगीकृतः तस्य र प्रत्याहार स्वीकारे प्रमाणं किम् इत्यस्मिन् विषये विचारः उपस्थाप्यते। तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रस्थं कयटवचनं र प्रत्याहार स्वीकारे प्रमाणम्। तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रे भाष्ये रुलुवर्णयोः मिथस्सावर्ण्य स्वीकारे तवलकारः इत्यत्र रपरत्वम् आशंक्य लपरत्वं वक्ष्यामि इति पतंजलिना प्रोक्तम्। अस्य भाष्यवचनस्य व्याख्यानावसरे कयटेन र प्रत्याहार रूपेण व्याख्यास्यामि इति उक्तम्। अर्थात तवल्लकार इति रूपसिद्धिः कथं भवति इति प्रश्नः पतंजलिना उपस्थापितः। यदि उरणरपरः इत्यनेन सूत्रेण रपरः स्यात् तर्हि तवर्कारः इति स्यात्, न तु तवल्कारः इति आशंक्य लपरत्वं वक्ष्यामि इति पतंजलिना उक्तम्। किन्तु लपरत्वं वक्ष्यामि इति भाष्यस्य कः आशयः इति जिज्ञासायां कयटेन उक्तं र प्रत्याहार रूपेण व्याख्यास्यामि, अर्थात लपरत्वम् इत्यस्य व्याख्या कयटेन कृता र प्रत्याहार रूपेण व्याख्यास्यामि इति। यदि लणसूत्रस्थः अकारः अनुनासिको न स्यात् तर्हि अकारस्य अनुबन्धत्वम् अपि न स्यात्। यतोहि उपदेशे अनुनासिक इति सूत्रेण अनुनासिकस्य अकारस्य एव इत्संज्ञा, अन्यस्य इत्संज्ञा नैव प्राप्नोति। इत्संज्ञावत्वम् अनुबन्धत्वम् एवंच र प्रत्याहारो न सिद्ध्यति। अतः कयटवचन प्रामाण्यात् लणसूत्रस्थस्य अकारस्य अनुनासिकत्वं सुपपन्नम्, एवंच र प्रत्याहारः सिद्धः जायते। र प्रत्याहारस्य प्रयोजन विषये चर्चा करिष्यते। र प्रत्याहारः भट्टोजी दीक्षितेन सिद्धान्तकौमुद्याम् अंगीकृतः, प्रदीप व्याख्यायाम् अपि कयटेन र प्रत्याहारः प्रतिपादितः। तर्हि र प्रत्याहारस्य किं प्रयोजनम् इति प्रश्नः समुदेति। अत्र उत्तरं भवति तवल्लकारः इति रूपसिद्धिः भवति। र प्रत्याहारस्य प्रयोजनं यथा कृष्णयुक्तरुद्धिः इत्यत्र आद्गुणः इति सूत्रेण गुणे अकारे जाते उरणरपरः इति सूत्रेण रपरत्वे कृष्णर्धि इति रूपं सिद्धं भवति। तथैव तव युक्त ऋकारः इति स्थिते आद्गुणः इति गुणे अकारे जाते, अर्थात ब घटकस्य अकारस्य एवं ऋकारस्य च उभयोः स्थाने गुणे एकादेशे अकारे कृते
लपरत्वं सिद्ध्यति। अर्थात उरणरपरः इति सूत्रे र भवति एकः प्रत्याहारः, र प्रत्याहारे र ल इति अनयोः बोधो भवति। तथा च रुः स्थाने अणादेशे रपरत्वं, लृ स्थाने अणादेशे लपरत्वं च सिद्ध्यति। अतः तवल्लकारः रूपसिद्धि भवति र प्रत्याहार ग्रहणस्य प्रयोजनम्। अत्र र प्रत्याहार विषये शंका आयाति। लणसूत्रस्थः अकारः अनुनासिकः, एवं च सः अकारः अनुबन्धः भवति, परन्तु र प्रत्याहारः ससशृङ्गायित एव प्रतिभाति। यतः असौ अकारानुबन्धः न अन्त्यः अपितु मध्यः। लण् सूत्रे मध्ये अकारः तिष्ठति, अन्त्यत्वं नास्ति। आदिरन्त्येन सहेता सूत्रेण र संज्ञायाः निष्पत्तिः न स्यात् इति शंका आयाति। परन्तु एतादृशी शंका न समीचीना। यतोहि र प्रत्याहारे यथा शंका जायते तथा इगादि प्रत्याहारे ईकारस्य आदित्वं नास्ति। अण् सूत्रे अयूण् इति सूत्रे इकारः मध्ये तिष्ठति, आदौ अकारः अस्ति, आदौ तु इकारः नास्ति। तथापि तत्र इक् प्रत्याहारः भवति। अतएव यथा इगादि प्रत्याहारे ईकारस्य आद्यत्व अभावात् एतादृशी शंका तत्र तु नोत्थाप्यते, तथैव अत्रापि लण् सूत्रस्थः अकारः न सूत्रस्य अन्त्यवर्णः, तथापि ईकारः अ इ उण् इत्यस्य आदिः नास्ति। यथा लण् सूत्रस्थः अकारः न अन्त्यः, तथैव इक् प्रत्याहारस्य इकारः न अन्त्यः। अत्र समाधानम् उपस्थाप्यते। वस्तुतः आदिरन्त्येन सहेता इति सूत्रे अवयवत्वेन बोधकाभ्याम् आद्यन्त शब्दाभ्याम् अवयवी समुदायः आक्षिप्यते। यथा पीनयों देवदत्तः दिवा न भुङ्क्ते, पीनो अयं देवदत्तः दिवा न भुङ्क्ते इति वाक्यम् अस्ति। अस्मात् वाक्यात् रात्रिभोजनम् आक्षिप्यते। देवदत्तः दिवा न खादति, किन्तु तस्य पीनत्वं स्थूलत्वं कथम् आयाति? अनेन आक्षेपः भवति, सः देवदत्तः रात्रि भोजने नूनं प्रवर्तते इति। अत्र यथा आक्षेपः भवति तथैव आद्यन्त शब्दाभ्यां मध्यगाः वर्णाः आक्षिप्यन्ते। यद्यपि समुदायस्य अणसंज्ञा विधीयते, तथापि लक्ष्ये समुदायस्य प्रयोगभावात् प्रत्येक अवयवस्य अणसंज्ञा विधीयते। यतोहि इको यणचि इति सूत्रं वर्तते। इक इति कथनेन इ उ रु लु चतुर्णां बोधः भवति। एवं च इगादि प्रत्याहारे इ उ ण रु लुक्
इति समुदायो बुद्ध्या परिकल्प्यते। तस्य समुदायस्य भवति इकारः आदिः। यथा ईकारः आदिः वा ईकारम् आदिवर्णम् अंगीकृत्य इक् प्रत्याहारः निर्मीयते, तथैव ओकारम् अन्त्यसंज्ञकम् इति मत्वा र प्रत्याहारः कल्पितः। तस्मात् लणसूत्रस्थः अकारः अनुबन्धः इति निर्णीयते। तदुक्तं दीक्षितेन शब्दकौस्तुभे अत्र अकारो अनुनासिकः प्रतिज्ञायते न तु हकारादिषु इव उच्चारणार्थः। तेन उरणरपरः इत्यत्र र प्रत्याहार ग्रहणं भवति। र प्रत्याहार ग्रहणे ज्ञापकं तु ऋकार लृकारयोः सावर्ण्य विधिरिति वार्तिक निर्देशः। र प्रत्याहार खंडनम अधुना विविच्यते। र प्रत्याहारः नागेशाय न रोचते। नागेशः र प्रत्याहारं न स्वीकरोति। तस्य मते लणसूत्रस्थः अकारो नानुनासिकः। कयटः दीक्षितादयः र प्रत्याहारं स्वीकुर्वन्ति, परन्तु नागेशः र प्रत्याहारस्य खण्डनं विदधाति। र प्रत्याहारस्य खण्डनाय बहूनि कारणानि नागेशेन प्रदत्तानि। तज्जथा आदौ पाणिनिमतम् उपस्थापयति नागेशः। पाणिनिना र प्रत्याहारः नाभिप्रेतः इति नागेशः कथयति। यद्यपि अष्टाध्याय्यं र प्रत्याहार विषये साक्षात् विचारः न दृश्यते। र प्रत्याहार अस्ति इति पाणिनिना नोक्तं, नास्ति इत्यपि नोक्तं, तथापि तस्य सूत्रस्य स्वरूपं किम् अस्ति, तस्मात् किम् अनुमीयते इत्यस्मिन् विषये नागेशः अतोल्रान्तस्य इति सूत्रं प्रमाणत्वेन उपस्थापयति। अतोल्रान्तस्य इति सूत्रं पाणिनिना प्रणीतं। तत्र रलयोः उभयोः उच्चारणं कृतं। यदि लणसूत्रघटकः अकारः अनुनासिकः स्यात् तर्हि र प्रत्याहार बोधक शब्द ग्रहणेन रलयोः बोधः संभवति। र प्रत्याहारेण एव लकारस्यापि बोधः सुलभः। अतः सूत्रे पृथक् लकारस्य उपादानं व्यर्थम्। तत्सामर्थ्यात् निश्चीयते यत् अकारः नानुनासिकः, अतः न संज्ञकः। एवं च र प्रत्याहाराभावात् सूत्रे र लयोः उपादानं चरित्रार्थम्। अनेन र प्रत्याहारः पाणिनिना नाङ्गीकृतः इति नागेशेन प्रतिपादितम्। द्वितीयं कारणं नागेशेन उपस्थापितम्। यदि लणसूत्रस्थम् अकारं गृहीत्वा र प्रत्याहारः अंगीक्रियेत तर्हि इको यणचि इति सूत्रे यणपदस्य स्थाने य प्रत्याहारेण व्यवहरेत् पाणिनिः। यथा यण इति प्रत्याहारः पाणिनिना व्यवहृतः,
किंतु लणसूत्रस्थस्य अकारस्य अंत्यत्वम् अंगीकृत्य य प्रत्याहारः करणीयः। अर्थात यत्र यत्र सूत्रेषु य प्रत्याहारेण लाघवं संभवति तत्र य प्रत्याहारेण प्रयोगः कर्तव्यः। एवं च गौरवभूतेन यन प्रत्याहारेण आचार्यस्य व्यवहारः असमीचीनः स्यात्। यथा इको यणचि इति सूत्रम् अस्ति, तत्र किं भवति न इकः स्थाने यण स्यात् इति सूत्रस्य अर्थः भवति। अत्र यण इति पदं पाणिनिना प्रयुक्तम्। यण इति एकः प्रत्याहारः, तत्र यण इत्यस्य स्थाने य इति वक्तव्यं स्यात्। एवं च इको यणचि इति सूत्रस्य स्थाने इको यचि इति सूत्रं करणीयं स्यात्। णकारस्य अनुच्चारणेन अर्धमात्रायाः लाघवं स्यात्। एवं च संयोगादेः रातो धातोः यणवतः इणो यण इत्यादौ यण प्रत्याहारेण प्रयोगः कर्तव्यः। यणवतः इत्यस्य स्थाने यवतः, इणो यणः इत्यस्य स्थाने य इणः इत्यादि न्यासे लाघवं स्यात्। अतः पाणिनि कर्तृकं यण प्रत्याहारम् आश्रित्य गुरुन्यासकरणम् अयुक्तं स्यात्। अनेन अनुमीयते यत्र प्रत्याहारः नास्ति। एवं च इग्जनः संप्रसारणम् इत्यादौ यणः इत्यस्य स्थाने यस्य इति न्यासे लाघवं भवति। अतएव इक् यस् संप्रसारणम् इति सूत्रं करणीयम्। अतः तत्र णकारेण एव प्रयोगः अस्तु। अतः बहुषु यणपद घटित सूत्रेषु अर्धमात्रा लाघवानुरोधेन य प्रत्याहारेण एव व्यवहरेत् इति नागेशेन प्रोक्तम्। अत्र बहुषु इति उक्तं न सर्वत्र इति। अनेन अकारस्य अनुनासिकत्वं न पाणिनेः अभिमतम् इति प्रतीयते। यदि य प्रत्याहारः पाणिनेः अभिमतः स्यात् तर्हि कथं यण इति निर्देशः तैः कृतः। तत्र रप्रत्याहारः नास्ति इति तृतीयं प्रमाणम् उपस्थापयति नागेशः। अत्र नागेशः कथयति भाष्ये अनुबन्धानां ग्रहणं भवति न वा इत्यस्मिन् विषये यदा विचारः जातः तत्र पतञ्जलिना हेतुत्रयं प्रदर्शितम्। अच् प्रत्याहारे अनुबन्धानां ग्रहणं न भवति इति प्रमाणयता भाष्यकृता पतञ्जलिना हेतुत्रयं प्रदर्शितम्। तद् यथा आचारात् अप्रधानत्वात् लोपश्च बलवत्तरः इति हेतुत्रयं तैः प्रदर्शितम्। प्रथमः हेतुः भवति आचारात्। आचारात् इत्यस्य अयम् आशयः भवति यत् पाणिनिना उपदेशे अजनुनासिक इति सूत्रं प्रणीतं। तत्र अनुनासिक शब्दः प्रयुक्तः। अनुनासिक इत्यत्र ककारे परे ईकारस्य यणादेशः न कृतः पाणिनिना। तत्र अनुनासिक इति पदे सकारः वर्तते, तदनन्तरम् इकारः, तदनन्तरं ककारः। यदि यच् प्रत्याहारे ककारः आगच्छति तर्हि
ककारम अच प्रत्याहार वर्णम मत्वा ईकारस्य स्थाने इको जनचीति सूत्रेण यकारादेशः प्राप्नोति। यदि अच प्रत्याहारे अनुबंधस्य ककारस्य ग्रहणं स्यात् तर्हि ककारस्य अच्त्वात् सकार घटकस्य ईकारस्य जनादेशः स्यात्। एवं च तृषि मृषि कृषेः इति सूत्रं पाणिनिना प्रणीतं। तत्रापि मकारे परतः यणादेशः पाणिनिना न विहितः। अतः आचार्यस्य पाणिनेः व्यवहारात् अनुमीयते यत् अच् प्रत्याहारे अनुबन्धानां ग्रहणं न भवति। द्वितीयः हेतुः भवति अप्रधानत्वात्, अर्थात् अच् प्रत्याहारे अच् वर्णानां हल प्रत्याहारे हल वर्णानां प्राधान्येन पाठो विहितः। प्रधान प्रधानयोः प्रधाने कार्य संप्रत्ययः इति न्यायेन अच् प्रत्याहारे णकारादीनाम् अनुबन्धानां ग्रहणं न संभवति। अप्राधान्यात् णकारादीनाम् अच् प्रत्याहारे न ग्रहणम् इति द्वितीयः हेतुः प्रदर्शितः पतञ्जलिना। तत्र तृतीयः हेतुः भवति लोपश्च बलवत्तरः। अच् प्रत्याहारे अनुबन्धानां ग्रहणं न भवति इति यत् तृतीयो हेतुः भाष्यकृता प्रदर्शितः लोपश्च बलवत्तरः इति। अस्य अयम् आशयः यत् पूर्वं वर्णानाम् उपदेशः तदुत्तरकालम् इत्संज्ञा तदुत्तरम् आदिरन्त्येन सहेता इति प्रत्याहारः इति क्रमः दर्शितः भाष्यकृता। तत्र अनेन प्रत्याहार सिद्धेः प्रागेव इत्संज्ञा लोपाभ्याम् अनुबन्धानां निवृत्तिः भवति। तथा च अजादि पदशक्ति ज्ञान समये णकारादीनाम् अनुबन्धानाम् अविद्यमानत्वात् तद्वर्ण निरूपिता शक्तिः आदिरन्त्येन सूत्रेण न बोध्यते। अतः अच् प्रत्याहारे तेषाम् अनुबन्धानां ग्रहणं न भवति। अर्थात् अच् प्रत्याहारे णकारः ककारः वकारः चकारः चत्वारः अनुबन्धाः सन्ति, तेषां बोधः न भवति इति भाष्यकारेण दर्शितम्। अस्य अयम् आशयः यत् अनुबन्धाः प्रत्याहारजन्य बोध विषयत्व भाववन्तः तस्य लोपः इति लोप शास्त्रीय उद्देश्यता वच्छेदक आक्रांतत्वात् इति अनुमानम् उपन्यस्तं पतञ्जलिना। अनुबन्धानाम् अच् प्रत्याहारे ग्रहणं न भवति इत्यस्मिन् विषये यः तृतीयः हेतुः प्रदर्शितः लोपश्च बलवत्तरः इति तस्य अनुमान प्रमाणेन पतञ्जलिना साधितम्। अनुबन्धाः कथं प्रत्याहारे न गृहीतः एतदर्थं तैः उक्तम्। यदि लण्सूत्रस्य अकारस्य अनुनासिकत्वं स्वीक्रियते तर्हि तस्य इत्संज्ञकत्वात् हलादि प्रत्याहारे अनुबन्धभूतस्य अकारस्य ग्रहणं न भवति। लोपशास्त्रस्य बलवत्वात् इति तृतीयो हेतुः प्रसक्तिः अत्र न संभवति। अतएव
अनुबंध मात्रस्य प्रत्याहार ग्रहणे ग्रहणाभावे भाष्योक्तस्य तस्य तृतीयो हेतुः स्वल्पदेश वृत्तित्व रूप अव्यापकत्वं स्यात्। अर्थात भाष्योक्तस्य तस्य लोपः इति लोपशास्त्रीय उद्देश्यतावच्छेदक आक्रांतत्व रूपस्य तृतीय हेतुः अनुबंधत्व रूप पक्षतावच्छेदक अपेक्षया अव्यापकत्वापत्तिः स्यात्। अतएव नागेशेन उच्यते लोपश्च बलवत्तरः इति तृतीय हेतुः अव्यापकत्वापत्तिः। इदम् अत्र तात्पर्यम् पर्वतो बह्निमान् धूमात् इत्यत्र यत्र यत्र पक्षतावच्छेदक पर्वतत्वं वर्तते तत्र तत्र धूमोऽपि वर्तते। यदि पर्वतत्वं विद्यते धूमश्च नास्ति तदा हेतुः धूमस्य पक्षतावच्छेदक पर्वतत्वापेक्षया अव्यापकत्वापत्तिः स्यात्। अतः भागासिद्धि दोषः भवेत् इति नागेशः ब्रवीति। अर्थात यत्र धूमो नास्ति तत्र वह्नेः अनुमतिः न भवेत्। यतो हि पक्षस्य एकस्मिन् भागे साध्यस्य वह्नेः सिद्धिः हेतुः धूमस्य अभावात् न जायते। हेतुः व्यापकत्वम् अस्माकम् इष्टं न तु अव्यापकत्वम्। अवच्छेदकावच्छेदेन अनुमति स्थले अव्यापकत्वापत्तिः दोषः स्वीक्रियते, परन्तु समानाधिकरण्येन अनुमिति स्थले अयं दोषः नास्ति। प्रकृते अनुमान प्रकारः इत्थं भवति। अनुबन्धाः पक्षः प्रत्याहारजन्य बोध विषयत्वाभाववन्तः साध्यं लोपशास्त्रीय उद्देश्यतावच्छेदक आक्रांतत्वात् हेतुः। तत्र पक्षतावच्छेदकः अनुबन्धः लणसूत्रस्थ अकारे वर्तते, परन्तु लोपशास्त्रीय उद्देश्यतावच्छेदक आक्रांतत्व रूप हेतुः नास्ति। अकारस्य अनुबन्धे हेतुः अप्रसक्तिः इत्थं भवति। अच् प्रत्याहारस्य सिद्धये चकारस्य इत्संज्ञा अपेक्षते। चकारस्य इत्संज्ञा हलन्त्यं सूत्रेण विधीयते। हल प्रत्याहारो यावान्न सिद्ध्यति तावत् अच् प्रत्याहार सिद्धिः न स्यात्। अतः अच् प्रत्याहार सिद्धेः पूर्वं हल प्रत्याहार सिद्धिः आवश्यकी। तस्मात् हल पदार्थ सिद्धेः पूर्वं अच् पदार्थ ज्ञानाभावात् उपदेशे अजनुनासिक इति सूत्रस्य वाक्यार्थबोधः न जातः। अतः अस्य सूत्रस्य अप्रवृत्त्या अकारस्य इत्संज्ञा न प्राप्नोति। एवं च लणसूत्रस्थ अकारे लोपशास्त्रीय उद्देश्यतावच्छेदक आक्रांतत्व रूपो हेतुः नास्ति। अनुबंधत्व रूपः पक्षतावच्छेदको वर्तते। इत्संज्ञा योग्यत्वम् अनुबंधत्वम्। अतः उक्त हेतुः अव्यापकत्वापत्तिः स्पष्टा। तस्मात् भाष्योक्तस्य तृतीयो हेतुः भागासिद्धि दोष परिहाराय लणसूत्र घटको ओकारो नानुनासिकः। अतएव न इत्संज्ञकः। अपरः दोषो अपि नागेशेन उपस्थाप्यते। लणसूत्रस्य अकारस्य अनुनासिकत्वेपि हल प्रत्याहार सिद्धेः प्राक् अच् पदार्थ ज्ञानाभावात् तस्य लोपः इति सूत्रेण अकारस्य लोपो न भवति। अतः हल प्रत्याहारे अकारस्य ग्रहणं स्यात्। प्रत्याहारे जातिपक्षः एव भाष्य सिद्धान्तः। एवं च
अनुनासिकस्य अकारस्य जातिपक्षे हल ग्रहणेन नानुनासिकस्य अकारस्यापि ग्रहणं स्यात् तथा सति मामांतरायस्य इत्यत्र अनुस्वारापत्तिः स्यात्। यदि हल प्रत्याहारे लणसूत्रस्थस्य अकारस्य ग्रहणं भवति तर्हि मामांतरायस्य इत्यत्र अनुस्वारः स्यात् इति दोषः प्रदत्तः। अर्थात अन् धातुः कोई प्रत्यय अनुनासिकस्य इति दीर्घे संबोधने हेयान इति केषांचित् मते अशब्दस्य द्वितीया बहुवचने आनिति रूपम हेयान मामत्रायस्व इत्यर्थके मामांतरायस्व इति प्रयोगे आनिति एतद् घटकस्य नकारस्य नछव्य प्रशान इति ऋत्वे अत्र अनुनासिकस्य पूर्वस्य तु वा इति अनुनासिक पक्षे मनुस्वारः इत्यनेन सूत्रेण अनुस्वारः स्यात्। यतोहि हल प्रत्याहारे अकारस्यापि ग्रहणेन हल परत्वात् मन्तस्य पदस्य अनुस्वारः स्यात्। जातिपक्षाश्रयणस्य फलं तु ह्रस्वाकारस्य इव दीर्घकारस्यापि हल प्रत्याहारे ग्रहणं भवति। पंचमः दोषः उपस्थापितः नागेशेन जातिपक्षाश्रयणेन अनुनासिककारेण निरनुनासिकस्यापि अकारस्य ग्रहणं भवति। तेन स्वस्ति इत्यत्र अस्ति घटकस्य अकारस्य हल ग्रहणेन ग्रहणात् एतत्तदः सुलोपो को अनन्य समासे हल इति सूत्रेण सुलोपः प्राप्नोति। अतः सोऽस्ति इति प्रयोगः नैव संभवति। तृतीयः दोषः भवति किंच प्रत्याहारे अनुबंधानां कथम अजग्रहणेषु न इति शब्देन भाष्ये अच् प्रत्याहारे एव अनुबंधानां ग्रहणं कुतो न भवति इति शंका कृता न हल प्रत्याहारे अकारस्य अनुनासिकत्वभावातेव प्रत्याहारे नाम वर्णसमाम्नाये अनुबंधानां इत्संज्ञकानां वर्णानां अजग्रहणेषु अत्संज्ञाग्राह्येषु अत्संज्ञावोध्येषु अकारादिषु कथं ग्रहणं न भवति इत्यर्थः अस्य प्रश्नस्य भाष्याः शङ्कायाः। ये एते अजबोधकेषु अ इ उण् आदिषु सूत्रेषु प्रत्याहारार्थम् अनुबन्धाः अजादिसंज्ञार्थम् अनुबध्यमानादयः क्रियन्ते तेषाम् अनुबन्धानाम् अजादि प्रत्याहारे कुतो ग्रहणं न भवति इति शंका उत्थापिता अच् प्रत्याहारे न तु हल प्रत्याहारे भाष्ये। यदि लण सूत्रस्य अकारो अनुबन्धः स्यात् तदा हल प्रत्याहारेपि विद्यमानस्य लण सूत्रस्य अकारस्य ग्रहणं कुतो न भवति इति शंका करणीया आसीत्, किन्तु एतादृशी शंका नैव कृता भाष्ये। अतः लण सूत्रस्थः अकारः नानुबन्धः इति प्रतीयते। प्रत्याहार ग्राह्येषु वर्णेषु तुल्यजातीयान् तुल्यजातीयेषु उपदिशति अचो अख्यु हलो हल्सु इति भाष्येऽपि दर्शितम्। हल प्रत्याहारबोध्येषु हलामेव उपदेशः अच् प्रत्याहारबोध्येषु तु स्वराणामेव उपदेशो गृह्यते। अतः तत्र तत्र अचाम् एव हलामेव च प्राधान्यात् तेषां संज्ञित्वं भाष्ये प्रोक्तम्। तत्र अपरः विचारः करिष्यते। हसादि प्रत्याहारे तग्ग्रहणापत्तिः इति शंका भवति। यदि हल्सु हलां प्राधान्यम् अस्ति तर्हि हसादि प्रत्याहार
पठितानाम् अनुबन्धानां ग्रहणं स्यात् मध्यपतितत्वात् इति शंका उदेति। वस्तुतः यं शंका न करणीयाः। अस्य समाधानम् इत्थं भवति। हकारादिषु प्रत्यक्षरं बारंबारं अकारस्य उच्चारणं कृतं पाणिनिना। उच्चारण सौकर्याय एतादृशी व्यवस्था कृता। अतः उच्चारणार्थरहितानां हल्वर्णानां तद्घटित प्रत्याहारे बोधो न भवति। एतादृश्यां कल्पनायाम् अस्य दोषस्य व्यावृत्ति स्यात्। अथवा हसादि प्रत्याहारे तघटित प्रयोगाणाम् अनविधानात् प्रयोगाभावः कल्पनीयः। अपरः प्रश्नः आगच्छति। यदि रप्रत्याहारः अस्माभिः न स्वीकरिष्यते तर्हि तवल्लकारः इति रूपसिद्धि कथं भवति? अतएव अधुना तवल्लकारः इति रूपसिद्धि प्रकारः विविच्यते। नागेशमते लकारस्थस्य अकारस्य अननुनासिकत्व कथनम् अप्रमाणिकम्, तथा च रप्रत्याहारः नास्त्येव। यदि रप्रत्याहारः न स्वीक्रियेत तर्हि तवल्लकार इत्यत्र लपरत्वं न सिद्ध्यति। वस्तुतः लपरत्वं सिद्ध्यर्थम् उरणरपरः सूत्रे लग्रहणम् अपि कर्तव्यम्। यथा ऋकारस्य लृकारस्य च स्थानिभेदात् तुल्यस्य सूत्रेण सवर्ण संज्ञा न प्राप्नोति, तदर्थं ऋलु वर्णयोः मिथः सावर्ण्यं वाच्यम् इति वार्तिकेन उभयोः सवर्ण संज्ञा विधीयते। तथैव वाचनिकं लपरत्वं कर्तव्यम् एव, परन्तु रप्रत्याहार साधन द्वारा न समाधेयम् इति नागेशस्य अभिमतम्। अधुना विचारः समाप्तः। तस्य पाठ्यस्य जः निष्कर्षः अधुना उपस्थाप्यते। प्रत्याह्रियन्ते संक्षिप्यन्ते वर्णाः यत्र इति प्रत्याहारः। प्रत्याहार इत्यत्र बाहुलकात् अधिकरणे अर्थे घञ् प्रत्ययः। प्रत्याहारश्च लाघवेन शास्त्रप्रवृत्त्यर्थः। प्रत्याहार शब्दस्य प्रयोगः पाणिनिना अष्टाध्यायी ग्रन्थे न कृतः। लणसूत्रस्थः अकारः अनुनासिकः, अतः इत्संज्ञकः। अकारस्य इत्संज्ञकत्वे फलं भवति रप्रत्याहार सिद्धिः। तुल्यस्य प्रयत्नं सवर्णम् इति सूत्रस्थं कयडवचनं रप्रत्याहार स्वीकारे प्रमाणम्। तवल्लकारः इति रूपसिद्धिर्भवति रप्रत्याहारस्य प्रयोजनम्। नागेशः रप्रत्याहारं न स्वीकरोति। नागेशमते लणसूत्रस्थः अकारः नानुनासिकः। पाणिनिमतं पतञ्जलिमतं च प्रदर्श्य रप्रत्याहारस्य खण्डनं विहितं नागेशेन। यदि रप्रत्याहारः स्यात् तर्हि अतोरान्तस्य इति सूत्रस्य स्थाने अतोरान्तस्य इति सूत्रं करणीयं स्यात्। यण् प्रत्याहारस्य स्थाने य प्रत्याहारः प्रयोक्तव्यः। अच् प्रत्याहारे अनुबन्धानां ग्रहणाभावे लोपश्च बलवत्तरः इति भाष्य प्रदत्तस्य तृतीयो हेतुः अव्यापकत्वापत्तिः स्यात्। हल् प्रत्याहारे अकारस्य ग्रहणे मामानुस्त्रायस्य इत्यत्र अनुस्वारापत्तिः स्यात्। सोऽस्ति इत्यादौ सुलोपापत्तिः स्यात्। तुल्यजातीयान् तुल्यदेशेषु उपदेशः अचो अख्यु हलाम हल, अतः रप्रत्याहारः न स्वीकरणीयः। एवं च तवल्लकारः इति रूपसिद्ध्यर्थम् उरणरपरः इति सूत्रे लग्रहणं कर्तव्यमेव इति सम्।